भूर्भुवः स्वः ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनात् मृत्युर्मुक्षीमामृता ॐ शवः भुवः भूषः सुन्दरम् ॐ सौराष्ट्रे सोमनाथं च श्रीशैले मल्लिकार्जुनम् उज्जयिन्यां महाकालम् ओंकारमल्लेश्वरम् करल्यां वैद्यनाथं वैदाकिन्यां भीमशङ्करम् शेखुगन्धे पुरामेशं नागेशं दारुकावने वाराणस्यां तु विश्वेशं त्र्यम्बकं गोमतीतटे हिमालये तु केदारं पुष्पेतं च शिवालये एतानि ज्योतिर्लिङ्गानि सायं प्रातः पठेत् नरः सप्तदं कृतं पापं स्वर्णेन विनश्यति ॐ कर्पूरगौरं करुणावतारं संसारसारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे तं भवानी सहितं नमामि।